अनारिकायाः जिज्ञासा। चतुर्दशः पाठः तस्य अभ्यासभागः भवतां समक्षे प्रस्तूयते। रुचिरा द्वितीयभागस्य संस्कृतशिक्षणे भवतां हार्दं स्वागतम्। अस्य भागस्य अधिगमप्रतिमानाः लर्निंग आउटकम्स। प्रिय छात्राः, अस्मिन् पाठे प्रदत्त अभ्यासमाध्यमेन वयं प्रश्नानां विषयानुसारम् अनुमानेन लिखितरूपेण तुलनात्मकरीत्या स्वविवेकेन व उत्तरप्रदाने सक्षमा भवेम। तदर्थं जानीमः अभ्यासः। प्रथमः प्रश्नः, उच्चारणं कुरुत। मन्त्री एष शब्दः कर्मकराः। अत्र भ्रातॄणाम्। अग्रिमः नेतरी। तदग्रिमः निर्माणम्। अग्रे जिज्ञासा। अग्रिमः उद्घाटनार्थं। तदग्रे अपृच्छत्। अग्रिमः भ्रात्रा। अग्रे पित्रे। तदग्रे पितृभ्याम्। अग्रिमः चिन्तयति। द्वितीयः प्रश्नः, अधोलिखित प्रश्नानाम् उत्तराणि लिखत। पाठं पूर्वम् अस्माभिः पठितं वर्तते। इदानीं तस्य पाठस्य अभ्यासभागे प्रश्नोत्तराणि। कस्याः महती जिज्ञासा वर्तते? कस्याः महती जिज्ञासा आसीत्? अनारिकायाः महती जिज्ञासा वर्तते इति उत्तरम्। मन्त्री किमर्थम् आगच्छति? मन्त्री उद्घाटनार्थम् आगच्छति इति उत्तरम्। अग्रिमः प्रश्नः, सेतोः निर्माणं के अकुर्वन्? कर्मकराः सेतोः निर्माणम् अकुर्वन् इति उत्तरम्। सेतोः निर्माणाय कर्मकराः प्रस्तराणि कुतः आनयन्ति? सेतोः निर्माणाय कर्मकराः प्रस्तराणि पर्वतेभ्यः आनयन्ति इति उत्तरम्। के सर्वकाराय धनं प्रयच्छन्ति? प्रजाः सर्वकाराय धनं प्रयच्छन्ति इति उत्तरम्। रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कुरुत। अत्र अनारिकायाः यहाँ पे अनारिका के स्थान पर आकारांत किम शब्द का स्त्रीलिंग प्रयोग करने पर प्रश्न निर्माण बनेगा। तरी किम शब्द से षष्ठी विभक्ति में क्या बनेगा? अनारिकायाः याः कस्याः मंत्री सेतो उद्घाटनार्थम् आगच्छति। उद्घाटनार्थम् इत्यस्मिन् स्थाने अर्थं किम शब्द योजने प्रश्न निर्माणं भविष्यति। उद्घाटन के स्थान पर किम जोड़ने से तो क्या बन जाएगा? उद्घाटनार्थं किम अर्थम। मंत्री किमर्थम् आगच्छति। कर्मकराः सेतोः निर्माणं कुर्वन्ति। कर्मकराः अकारांत पुल्लिंग शब्दः अस्ति। अकारांत पुल्लिंग के स्थान पे क्या आएगा? किम शब्द से बहुवचन में। अकारांत पुल्लिंग बहुवचन में किम से क्या बनता है? के सेतोः निर्माणं कुर्वन्ति। इदानीं पर्वतेभ्यः प्रस्तराणि आनीय सेतोः निर्माणं भवति। पर्वतेभ्यः अकारांत पर्वत शब्द से
चतुर्थी और पंचमी विभक्ति बहुवचन में पर्वतेभ्य बना है। तो यहाँ पे किम शब्द अकारांत से चतुर्थी विभक्ति का बहुवचन रूप रखने पर क्या बनेगा? केभ्यः। तर्हि प्रश्नं किं जातं? केभ्यः प्रस्त्राणि आनीय सेतो निर्माणं भवति। पर्वतेभ्यः केभ्यः कर्मकराः के उद्घाटनार्थं किम् अर्थं? नारिकायाः या कस्याः इति भवन्तः अपि चिन्तयन्तु। जनाः सर्वकाराय देशस्य विकासार्थं धनं ददति इत्यत्र सर्वकाराय किम शब्द से अकारांत शब्द सर्वकार से चतुर्थी विभक्ति में कस्मै इति पदं योजनेन प्रश्न निर्माणं भवति जातं। जनाः कस्मै देशस्य विकासार्थं धनं ददति। इदानीं चतुर्थः प्रश्नः। उदाहरणानुसारं लिखत। पितृ शब्द से पिता, भ्रातृ से भ्रात्रा, पिता से बहुवचन में बन रहा है प्रथम बहुवचन में पितरः, भ्रातृ से भ्रात्रः, दात्री से दात्रम, धात्री से धात्रम, दात्री शब्दात दात्रिन, धात्री शब्दात धात्रिन, धात्री शब्दात धात्रा, कर्तृ शब्दात कर्त्रा, धात्री शब्दात धात्रीभिः, कर्तृ शब्दात कर्तृभिः, नेत्री शब्दात नेत्रीभ्यां, विधात्री शब्दात विधातृभ्यां, नेत्री शब्दात नेत्रीभ्यः, विधात्री शब्दात विधातृभ्यः, कर्तृ शब्दात कर्तुः, हर्तृ शब्दात हर्तुः, कर्तृ शब्दात कर्तृभ्यां, हर्तृ शब्दात हर्तृभ्यां, पितृ शब्दात पितुः, भ्रातृ शब्दात भ्रातुः, पितृ शब्दात पितॄणां, भ्रातृ शब्दात भ्रातॄणां, सवित्री शब्दात सवित्रोः, अभिनेत्री शब्दात अभिनेत्रोः, सवित्री शब्दात सवित्रीषु, अभिनेत्री शब्दात अभिनेत्रीषु, जामात्री शब्दात हे जामाता, नप्तृ शब्दात हे नप्तः, जामात्री शब्दात हे जामातारो, नप्तृ शब्दात हे नप्तरो, जामात्री शब्दात हे जमातारः, नप्तृ शब्दात हे नप्तरः इति रूपम्। इदानीं पंचमः प्रश्नः। कोष्ठकेभ्यः समुचितपदानि चित्वा रिक्तस्थानानि पूरयत्। ब्रैकेट में दिए गए शब्दों में से सही शब्द का चयन करके खाली स्थानों की पूर्ति करें। अहम प्रातः रिक्तस्थानं सह भ्रमणाय गच्छामि। पितुः पित्रा इत्यत्र पित्रा। अग्रिमः बाला आपणात् रिक्तस्थानं फलानि आनयति। कस्मै? भ्रात्रे। अग्रिमः कर्मकराः सेतोः निर्माणस्य रिक्तस्थानं भवन्ति। निर्माणस्य कर्मकराः कर्तारः। इदानीं मम तु एतेषां प्रश्नानाम् उत्तरम् अददात। मम तु पिता पितरः। मम तु मम पिता। अग्रिमः तब रिक्तस्थानं कुत्रजीविकोपार्जनं कुरुतः। कुरुतः तः यहाँ पे द्विवचन में कुरुतः तर्हि भ्रातरौ। तब भ्रातरौ कुत्रजीविकोपार्जनं कुरुतः। इदानीं क्रियापदानि संयोज्य लिखत। यथा योग्यं लिखत। कथम्? अत्र चित्रं दृष्ट्वा धारयन्ति बालाः बस् यानं छत्रं ते आरोहन्ति। अत्र क्रियापदानि आरोहन्ति धारयन्ति च। तर्हि प्रथमः बालाः वर्षायां गच्छन्ति इति प्रथमः वाक्यः। बस् किम् आगच्छति? बस् यानम् आगच्छति। छात्राः किं कुर्वन्ति? ते बस् याने आरोहन्ति। बाला अन्यत् किं कुर्वन्ति? ते छत्रं धारयन्ति इति। बालाः वर्षायां गच्छन्ति इति अपि योजनीयम्। वर्षायां गच्छन्ति। प्रश्नः
प्रश्नाः अधोलिखितपदानि अधीत्य वाक्यानि रचयत्। प्रश्नाः सरलाः सन्ति। नवीनः विद्यालयः नवीनः न अस्ति। प्रातः अहं प्रातः पठामि। आगच्छति सः आगच्छति। प्रसन्नः रामः प्रसन्नः अस्ति इति। अनेनैव साकम् अद्यतनीय पाठ्यवस्तु पूर्णतां याति। अग्रिमं भागम् आदाय पुनः उपस्थिताः भविष्यामः। तावत्पर्यन्तं सर्वेषां हार्दिकः धन्यवादः।